अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। शीतकालीनं पर्यटनं वर्धयितुम् अद्य प्रधानमन्त्री नरेन्द्र मोदी उत्तराखण्ड राज्यं गच्छति। मुखवास्थले मातुः गङ्गायाः कुर्यात् दर्शनम् अथ पूजनं। पदप्रचारयात्रायै द्विचक्रिका प्रचारयात्रायै च प्रदर्शयेत् हरितध्वजं। तावत् हर्षिलस्थले असौ जनसभामपि सम्बोधयेत्। लंडन नगरे कश्मीर संबद्धे प्रश्ने विदेशमन्त्रिणः वक्तव्यम्। पाकिस्तान देशेन कृतस्य कश्मीर भागस्य अवैध ग्रहणस्य पुनः प्राप्ति सति सकलानामपि कश्मीर समस्यानां भविष्यति समाधानम्। पंजाब प्रदेशे प्रशासनं कृषकं च अन्तरा मतभेदः। चण्डीगढ़ नगरं गच्छतः कृषकान् विरुध्य कठोराचरणम्। अनेकेषु स्थलेषु कृषकाणां प्रदर्शनं। यातायातावरोधकारणात् सामान्यजनाः दृष्टाः त्रस्ताः। उत्तरप्रदेशस्य संभल स्थले रमजान होली ईद इति पर्वायोजनात् प्राक् आरक्षिबलानां सुरक्षा निरीक्षण यात्रा। शान्तिव्यवस्थायाः विरोधे आचरतः जनान् विरुध्य कार्याचरणस्य निर्देशः। अन्ते तावत् चैंपियंस ट्रॉफी इत्येतस्याः क्रिकेट प्रतियोगितायाः निर्णायकचक्रे भारतेन समं खेलिष्यति न्यूजीलैंड दलम्। द्वितीये उपान्त्यचक्रे न्यूजीलैंड दलेन पराभूतं दक्षिणाफ्रीका दलं तावत् मार्च मासस्य 9 दिनाङ्के आयोजयिष्यते प्रतियोगितायाः निर्णायकस्पर्धा। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तराखण्ड राज्यं गच्छति। तत्र हि असौ मुखवास्थले मातुः गङ्गायाः शीतकालीन प्रवासस्थले दर्शनं पूजनं च समाचरे। सममेव प्रधानमन्त्री मोदी तत्र आयोज्यमानां पदप्रचारयात्रां द्विचक्रिका प्रचारयात्रां च हरितध्वज प्रदर्शन पुरस्सरं समारभेत। ततः परं प्रधानमन्त्री तत्र हर्षिलस्थले एकं सार्वजनिक समारोहं सम्बोधयेत्। ध्येयं यत् उत्तराखण्ड प्रशासनेन ऐषमः शीतकालीन पर्यटन कार्यक्रमः समारब्धः अस्ति। एतस्य कार्यक्रमस्य उद्देश्यं धार्मिक पर्यटनस्य संवर्धनम् अथ स्थानीयार्थव्यवस्थां समेत्य पर्यटनद्वारा व्यवसायवर्धनम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अर्थसङ्कल्पसत्रानन्तरं गतदिने आयोजितं सम्मेलनं सम्बोधितवान्। जनाः अर्थव्यवस्था अथ नवाचारे निवेशः इति विषयमधिकृत्य आयोजिते एतस्मिन् सम्मेलने प्रभूतसङ्ख्यायां हितधारकाः सम्मिलिताः अभवन्। अत्रान्तरे आयोजितेषु 29 सत्रेषु प्रायः 100 विषयविशेषज्ञाः 25,000-दपि अधिकं प्रतिभागिनः उपस्थिताः आसन्। प्रधानमन्त्री तावत् ऐषमः अर्थसङ्कल्पपत्रं देशस्य भविष्यार्थं प्रारूपत्वेन प्रतिपादितवान् अथ उक्तवान् यत् अस्माभिः अर्थसङ्कल्पपत्रे कृत्रिमबुद्धिमत्ताद्वारा सञ्चालिताय शिक्षानुसन्धानाय 500 कोटि मुद्रा आवंटिता अस्ति। भारत एआई की क्षमताओं को विकसित करने के लिए नेशनल लार्ज लैंग्वेज मॉडल की स्थापना भी करेगा। इस दिशा में हमारे प्राइवेट सेक्टर को भी दुनिया से एक कदम आगे रहने की जरूरत है। एक रिलायबल, सेफ और डेमोक्रेटिक देश जो एआई में इकोनॉमिकल सॉल्यूशंस दे सके, विश्व को उसका इंतजार है। आप इस सेक्टर में अभी जितना इन्वेस्ट करेंगे, भविष्य में उतना ही एडवांटेज आपको मिलेगा। प्रधानमन्त्री इतोपि कथितवान् यत् निवेशलक्ष्यानुसारं जनेषु शिक्षा, कौशलविकासः, स्वास्थ्यमिति स्तम्भत्रयम् अस्ति। तावत् प्रधानमन्त्रिणा कथितं यत् प्रशासनेन विगतेषु 10 वर्षेषु प्रायः 3 कोटितः अपि अधिकयुवभ्यः कौशलविकासप्रशिक्षणं प्रदत्तम्। अत्रान्तरे तेन देशस्य विकासदिशि
उत्थापयिष्यमाणानां च महत्त्वपूर्णानां पदक्रमाणाम् उल्लेखमपि कृतवान्। सहैव पर्यटनक्षेत्रे आजीविकावसरसम्बद्धे सम्भावनाविषये प्रधानमन्त्री कथितवान् यत् एतस्य क्षेत्रस्य विकासार्थं बृहत्तमपदक्रमाः उत्थाप्यमानाः सन्ति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी श्वः अर्थात् शुक्रवासरे सिल्वासा स्थलं गमिष्यति। तत्र प्रधानमन्त्री दादरा नगर हवेली दमन दीवयोः अनेकासां विकासपरियोजनानां शुभारम्भम् अथ शिलान्यासं कुर्यात्। विदेशमन्त्री डॉक्टर एस जयशंकरः ब्रिटेन यात्रावधौ लण्डन नगरे आयोजिते एकस्मिन् कार्यक्रमे पाकिस्तान कश्मीर इत्यनयोः प्रकरणे वार्तां कृतवान्। पाकिस्तानाधिकृतं कश्मीरक्षेत्रम् आलक्ष्य विदेशमन्त्री उक्तवान् यत् पाकिस्तानदेशः यदा अनधिकृतरूपेण उपयुज्यमानं कश्मीरवर्तिभागं त्यक्ष्यति तदा कश्मीरस्य सर्वसमस्यानां समाधानं स्वतः भविष्यति। Removing Article 371, then restoring growth and economic activity and social justice in Kashmir was step number 2. Holding elections, which were done with a very high turnout, was step number 3. I think the part we are waiting for is the return of the stolen part of Kashmir, which is on the under illegal Pakistani occupation. When that's done, I assure you, Kashmir solved. पंजाब प्रदेशस्य मुख्यमन्त्रिणः भगवन्त मान इत्येतस्य अथ कृषकाणां मध्ये मनभेदः अनुक्रमं वर्धते। बुधवासरे प्रदर्शनार्थं कृषकाः यदा चण्डीगढ़ नगरं गच्छन्ति स्म तदा आरक्षिबलैः ते बलात् अवरुद्धाः। एतदनन्तरं चण्डीगढ़ मार्गे एव स्थित्वा कृषकाः अवरोध प्रदर्शनं समारब्धवन्तः। ध्येयं यत् मुख्यमन्त्री भगवन्त मानः कृषकैः समं समाचरिते उपवेशनावधौ एव क्रुद्धः भूत्वा ततः निर्गतः आसीत्, यस्यानन्तरं पञ्जाबारक्षिबलेन अनेके कृषकनेतारः निगडिताः आसन्। पञ्जाबारक्षिबलस्य कथनमस्ति यत् प्रदर्शनकारिणः कृषकाः कथमपि चण्डीगढं यावत् प्राप्तुम् अनुमताः नैव भविष्यन्ति। आरक्षिभिः तावत् प्रदर्शनकारिणः कृषकान् अवरोद्धुं चण्डीगढ़ मोहाली सीम्नि अवरोधकाः स्थापिताः सन्ति। उत्तरप्रदेशस्य संभल स्थले रमजान होली ईद इति पर्वायोजनात् प्राक् आरक्षिबलैः सुरक्षादृशा निरीक्षणयात्रा समाचरिता। शान्तिव्यवस्थायाः विरोधे आचरतः जनान् विरुध्य कार्याचरणस्य निर्देशाः तत्र प्रदत्तं गताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या राष्ट्रपतिभवने दक्षिणभारतीयराज्यानां विशेषता संवलितस्य विविधतायाः अमृतमहोत्सवः इत्याख्यस्य कार्यक्रमस्य द्वितीयं संस्करणम् उद्घाटयत्। अत्रान्तरे राष्ट्रपतिपदासीना भारतस्य दक्षिणवर्तिराज्यानां प्रदर्शितानि विविधकेन्द्राणि गत्वा प्रदर्शनीयम् अवलोकितवती। दक्षिणवर्तिराज्यानां राज्यपालाः, केन्द्रीयमन्त्रिणः अथ अनेके गणमान्याः अपि राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया सह उपस्थिताः आसन्। एतस्मिन् अवसरे अर्थात् भारतीयसंस्कृतेः समृद्धिविविधतयोः महोत्सवस्य द्वितीयसंस्करणस्य शुभारम्भकाले राष्ट्रपतिवर्या सर्वेभ्यः अपि शुभकामनाः प्रदत्तवती। आज भारतीय संस्कृति की समृद्धि और विविधता के इस महोत्सव में दूसरे संकल्प के शुभारंभ के अवसर पर मैं आप सबको बहुत बहुत बधाई देती हूँ। ये हम सब के लिए प्रसन्नता का विषय है कि राष्ट्रपति भवन में देश के दक्षिणी राज्य की समृद्ध परंपरा और सांस्कृतिक विरासत की झलक सब लोग देख पाएंगे। मुझे विश्वास है कि इस उत्सव के माध्यम से देश के दक्षिणी राज्यों की कला संस्कृति का अधिक प्रचार प्रसार होगा और एक भारत श्रेष्ठ भारत की सोच को आगे बढ़ाने का भी हमें अवसर मिलेगा। केन्द्रीय मंत्री अश्विनी वैष्णवः गतदिने केन्द्रीय मन्त्रिमण्डले गृहीतानां निर्णयानां विषये सूचितवान्। असौ उक्तवान् यत् केन्द्रीय मन्त्रिमण्डलेन राष्ट्रिय रज्जुमार्ग विकास कार्यक्रमस्य पर्वतमाला परियोजनायाः अन्तर्गतम् उत्तराखण्डे सोनप्रयागतः केदारनाथ स्थलं यावत् 12.9 किलोमीटर मितायाः सुदीर्घ रज्जुमार्ग परियोजनायाः विकासः अभिस्वीकृतः। एतेन परियोजना निर्माणेन प्रायः 8 होरावधिकी यात्रा केवलं 36 कालांशेषु एव प्रपूरिता भविष्यति।
सममेव केन्द्रीयमन्त्री अश्विनी वैष्णवः एतदपि सूचितवान् यत् 700,200 अपि अधिकमुद्रायाः व्ययेन हेमकुण्ड साहिब स्थलाय अपि रज्जुमार्गः निर्मास्यते। तदर्थमपि मन्त्रिमण्डलेन स्वीकृतिः प्रदत्ता अस्ति। दिल्ली स्थितस्य इग्नू अर्थात् इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालयस्य 38तमः दीक्षांत समारोहः ह्यः सम्पन्नताङ्गतः। एतस्मिन् दीक्षांत समारोहे 16,000,300,000 छात्रेभ्यः विविध पाठ्यक्रमान्तर्गतम् उपाधयः प्रदत्तं गताः। अवधेयं यत् अस्य विश्वविद्यालयस्य इतिहासे एषा हि संख्या एतावता सर्वाधिकी अवर्तत। दीक्षांत समारोहः एषः नवदिल्ली स्थितम् इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालयस्य मुख्यालयं समेत्य सर्वेषु क्षेत्रीय केन्द्रेषु किं च विदेशस्थितेषु केन्द्रेषु अपि युगपद् एव आयोजितम् आसीत्। केन्द्रीयः शिक्षामन्त्री धर्मेन्द्र प्रधानः दृश्यश्रव्यपरान्तर्जालमाध्यमेन दीक्षांत समारोहं समबोधयत्। इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालयः विश्वस्मिन्नपि सर्वतः बृहति मुक्त विश्वविद्यालयेषु अग्रत्वं भजते, यस्मिन् 3,00,000 छात्राः अध्ययनरताः सन्ति। ऐषमः राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीया प्रतिनिधिसभा बेंगलुरु नगरे आयोक्ष्येत। बेंगलुरु नगरस्य चेन्नहल्ली स्थिते जनसेवा विद्या केन्द्र परिसरे एषा सभा भविष्यति। मार्च मासस्य 21तः 23 दिनाङ्कपर्यन्तं प्रवर्तयिष्यमानायां सभायां संघस्य 100-वर्षपूर्तिसन्दर्भे करिष्यमाणानां कार्यक्रमाणां चर्चा भविष्यति। त्रिदिवसीयायाम् क्रीडावार्तायां चैंपियंस ट्रॉफी इत्येतस्याः क्रिकेट प्रतियोगितायाः द्वितीये उपान्त्यचक्रे न्यूजीलैंड दलेन दक्षिणाफ्रीका दलं 50 धावनाङ्कैः पराभूतम्। न्यूजीलैंड दलेन स्पर्धायां 62,300 धावनाङ्काः निर्मिताः आसन्। प्रत्युत्तरे दक्षिणाफ्रीका दलं 9 स्तोभहानिपुरस्सरं 12,300 धावनाङ्कान् एव निर्मातुं शक्तवत्। डेविड मिलर इत्यसौ तु शताङ्कम् अर्जितवान्। तावत् न्यूजीलैंड दलेन दक्षिणाफ्रीका दलं पराजित्य निर्णायकचक्रे स्थानम् अर्जितम्। निर्णायकचक्रे च न्यूजीलैंड दलं रविवासरे भारतीयं दलं सम्मुखीकरिष्यति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।